श्री परमात्मने नमः। श्रीमद्भगवद्गीता अद तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच ज्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणा मनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेवा सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। यस्त्विन्द्रियाणि मनसा नियम्य रभतेऽर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते। नियतं कुरु कर्मत्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर सह यज्ञः प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वम् एष वोस्त्विष्टकामदक्
देवान् भावयतानेन देवान् भावयतानेन ते देवा भावयन्तु वः ते देवा भावयन्तु वः परस्परं भावयन्तः परस्परं भावयन्तः श्रेयः परमवाप्स्यथा श्रेयः परमवाप्स्यथा इष्टान् भोगान् हि वो देवाः इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञभाविताः दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायैभ्यः तैर्दत्तानप्रदायैभ्यः यो भुङ्क्तेस्तेन एव सः यो भुङ्क्तेस्तेन एव सः यज्ञशिष्टासिनः सन्तः यज्ञशिष्टासिनः सन्तः मुच्यन्ते सर्वकिल्बिषैः मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वगं पापाः भुञ्जते ते त्वगं पापाः ये पचन्त्यात्मकारणात् ये पचन्त्यात्मकारणात् अन्नाद्भवन्ति भूतानि अन्नाद्भवन्ति भूतानि पर्जन्यादन्नसम्भवः पर्जन्यादन्नसम्भवः यज्ञाद्भवति पर्जन्यः यज्ञाद्भवति पर्जन्यः यज्ञः कर्मसमुद्भवः यज्ञः कर्मसमुद्भवः कर्म ब्रह्मोद्भवं विद्धि कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवं ब्रह्माक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितं नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रम् एवं प्रवर्तितं चक्रं नानुवर्तयतीह यः नानुवर्तयतीह यः अगायुरिन्द्रियारामः अगायुरिन्द्रियारामः मोघं पार्थ स जीवति मोघं पार्थ स जीवति यस्त्वात्मरतिरेव स्यात् यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते तस्य कार्यं न विद्यते नैव तस्य कृतेनार्धः नैव तस्य कृतेनार्धः न कृतेनेह कश्चन न कृतेनेह कश्चन न चास्य सर्वभूतेषु न चास्य सर्वभूतेषु कश्चिदर्धव्यपाश्रयः कश्चिदर्धव्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः परमाप्नोति पूरुषः कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसंग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः
स यत्प्रमाणं कुरुते स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते लोकस्तदनुवर्तते। न मे पार्दास्ति कर्तव्यं न मे पार्दास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि वर्त एव च कर्मणि। यदि ह्यहं न वर्तेयं यदि ह्यहं न वर्तेयं जातु कर्मण्यतन्द्रितः जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः मनुष्याः पार्थ सर्वशः। उत्सीदेयुरिमे लोकाः उत्सीदेयुरिमे लोकाः न कुर्यां कर्म चेदहं न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्यां शङ्करस्य च कर्ता स्याम् उपहन्यामिमाः प्रजाः उपहन्यामिमाः प्रजाः। सक्ताः कर्मण्यविद्वांसः सक्ताः कर्मण्यविद्वांसः यदा कुर्वन्ति भारत यदा कुर्वन्ति भारत कुर्याद्विद्वांस्तदा सक्तः कुर्याद्विद्वांस्तदा सक्तः चिकीर्षुर्लोकसङ्ग्रहं चिकीर्षुर्लोकसङ्ग्रहम्। न बुद्धिभेदं जनयेत् न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनाम् अज्ञानां कर्मसङ्गिनां जोषयेत् सर्वकर्माणि जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् विद्वान् युक्तः समाचरन्। प्रकृतेः क्रियमाणानि प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः गुणैः कर्माणि सर्वशः। अहङ्कारविमूढात्मा अहङ्कारविमूढात्मा कर्ताहमिति मन्यते कर्ताहमिति मन्यते। तत्त्ववित्तु महाबाहो तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणकर्मविभागयोः। गुणागुणेषु वर्तन्ते गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते इति मत्वा न सज्जते। प्रकृतेर्गुणसम्मूढा प्रकृतेर्गुणसम्मूढा सज्जन्ते गुणकर्मसु सज्जन्ते गुणकर्मसु। तान् कृत्स्नविदो मन्दान् तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत् कृत्स्नविन्न विचालयेत्। मयि सर्वाणि कर्माणि मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा सन्न्यस्याध्यात्मचेतसा। निराशीर्निर्ममो भूत्वा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः युध्यस्व विगतज्वरः। ये मे मतमिदं नित्यं ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः अनुतिष्ठन्ति मानवाः। श्रद्धावन्तो न सूयन्तः श्रद्धावन्तो न सूयन्तः। मुच्यन्ते तेऽपि कर्मभिः मुच्यन्ते तेऽपि कर्मभिः। ये त्वेतदभ्यसूयन्तः ये त्वेतदभ्यसूयन्तः नानुतिष्ठन्ति मे मतम्
नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढांस्तान् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः विद्धि नष्टान चेतसः सदृशं चेष्टते स्वस्याः सदृशं चेष्टते स्वस्याः प्रकृते ज्ञानवानपि प्रकृते ज्ञानवानपि प्रकृतिं यान्ति भूतानि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति निग्रहः किं करिष्यति इन्द्रियस्येन्द्रियस्यार्धे इन्द्रियस्येन्द्रियस्यार्धे रागद्वेषौ व्यवस्थितौ रागद्वेषौ व्यवस्थितौ तयोर्न वशमागच्छेत् तयोर्न वशमागच्छेत् तौ ह्यस्य परिपन्थिनौ तौ ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः स्वधर्मे निधनं श्रेयः परधर्मो भयावहः परधर्मो भयावहः अर्जुन उवाच अदकेन प्रयुक्तोऽयम् अदकेन प्रयुक्तोऽयं पापं चरति पूरुषः पापं चरति पूरुषः अनिच्छन्नपि वार्ष्णेय अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः बलादिव नियोजितः श्रीभगवान् उवाच काम एष क्रोध एषः काम एष क्रोध एषः रजोगुणसमुद्भवः रजोगुणसमुद्भवः महाशनो महापाप्मा महाशनो महापाप्मा विद्येनमिह वैरिणं विद्येनमिह वैरिणं धूमेनाव्रियते वह्निः धूमेनाव्रियते वह्निः यदा दर्शो मलेन च यदा दर्शो मलेन च यदोल्बेनावृतो गर्भः यदोल्बेनावृतो गर्भः तदा तेनेदमावृतं तदा तेनेदमावृतम् आवृतं ज्ञानमेतेन आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय कामरूपेण कौन्तेय दुष्पूरेणानलेन च दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धिः इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते अस्याधिष्ठानमुच्यते एतैर्विमोहयत्येषः एतैर्विमोहयत्येषः ज्ञानमावृत्य देहिनं ज्ञानमावृत्य देहिनं तस्मात् त्वमिन्द्रियाण्यादौ तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभा नियम्य भरतर्षभा पाप्मानं प्रजहिह्येनं पाप्मानं प्रजहिह्येनं ज्ञानविज्ञाननाशनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुः इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः मनसस्तु परा बुद्धिः यो बुद्धेः परतस्तु सः यो बुद्धेः परतस्तु सः
एवं बुद्धेः परं बुद्ध्वा एवं बुद्धेः परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुं महाबाहो जहि शत्रुं महाबाहो कामरूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। सर्वं श्रीकृष्णार्पणमस्तु। स्वस्ति।